ॐ नमस्ते अस्तु आयतेः नमस्ते अस्तु परायते नमस्ते रुद्रतिष्ठात् आसीनायुत्तते नमः। ॐ नमस्ते अस्तु आयतेः नमस्ते अस्तु परायते नमस्ते रुद्रतिष्ठात् आसीनायुत्तते नमः। ॐ नमस्ते अस्तु आयतेः नमस्ते अस्तु परायते नमस्ते रुद्रतिष्ठात् आसीनायुत्तते नमः। ॐ नमस्ते अस्तु आयतेः नमस्ते अस्तु परायते नमस्ते रुद्रतिष्ठात् आसीनायुत्तते नमः। ॐ नमस्ते अस्तु आयतेः नमस्ते अस्तु परायते नमस्ते रुद्रतिष्ठात् आसीनायुत्तते नमः। ॐ नमस्ते अस्तु आयतेः नमस्ते अस्तु परायते नमस्ते रुद्रतिष्ठात् आसीनायुत्तते नमः। ॐ नमस्ते अस्तु आयतेः नमस्ते अस्तु परायते नमस्ते रुद्रतिष्ठात् आसीनायुत्तते नमः। ॐ नमस्ते अस्तु आयतेः नमस्ते अस्तु परायते नमस्ते रुद्रतिष्ठात् आसीनायुत्तते नमः। ॐ नमस्ते अस्तु आयतेः नमस्ते अस्तु परायते नमस्ते रुद्रतिष्ठात् आसीनायुत्तते नमः। ॐ नमस्ते अस्तु आयतेः नमस्ते अस्तु परायते नमस्ते रुद्रतिष्ठात् आसीनायुत्तते नमः। ॐ नमस्ते अस्तु आयतेः नमस्ते अस्तु परायते नमस्ते रुद्रतिष्ठात् आसीनायुत्तते नमः। ॐ नमस्ते अस्तु आयतेः नमस्ते अस्तु परायते नमस्ते रुद्रतिष्ठात् आसीनायुत्तते नमः। ॐ नमस्ते अस्तु आयतेः नमस्ते अस्तु परायते नमस्ते रुद्रतिष्ठात् आसीनायुत्तते नमः। ॐ
नमस्ते अस्तु आयतेः नमस्ते अस्तु परायते नमस्ते रुद्रतिष्ठात् आसीनायुत्तते नमः ॐ नमस्ते अस्तु आयतेः नमस्ते अस्तु परायते नमस्ते रुद्रतिष्ठात् आसीनायुत्तते नमः ॐ नमस्ते अस्तु आयतेः नमस्ते अस्तु परायते नमस्ते रुद्रतिष्ठात् आसीनायुत्तते नमः ॐ नमस्ते अस्तु आयतेः नमस्ते अस्तु परायते नमस्ते रुद्रतिष्ठात् आसीनायुत्तते नमः ॐ नमस्ते अस्तु आयतेः नमस्ते अस्तु परायते नमस्ते रुद्रतिष्ठात् आसीनायुत्तते नमः ॐ नमस्ते अस्तु आयतेः नमस्ते अस्तु परायते नमस्ते रुद्रतिष्ठात् आसीनायुत्तते नमः ॐ नमस्ते अस्तु आयतेः नमस्ते अस्तु परायते नमस्ते रुद्रतिष्ठात् आसीनायुत्तते नमः ॐ नमस्ते अस्तु आयतेः नमस्ते अस्तु परायते नमस्ते रुद्रतिष्ठात् आसीनायुत्तते नमः ॐ नमस्ते अस्तु आयतेः नमस्ते अस्तु परायते नमस्ते रुद्रतिष्ठात् आसीनायुत्तते नमः